योगहीनो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढस्तङ्कर्षणोच्युतः वर्णो वारुणो वृक्षः पुष्पराक्षो महामनाः भगवान् भगवानन्दी वनमाली वनायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गनिशस्तवः सुधन्वा खण्डपरशुद्धारुणो द्रविणप्रदः सर्वदृग्यासो वाचस्पतिरयोनिजः कृसामासामगस्साम निर्वाणं व्यजनं विषय संन्यासगच्छनशान्तो विपा शान्तिपरायणं शुभाङ्गशान्तिरस्रक्षा कुमुदकोलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तिनिवृतात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवत्सा श्रीवास श्रीपति श्रीमदाम्बरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वन्दशदानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदीर्ण सर्वदश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोकनः अनिरुद्धो प्रतिहतः प्रद्युम्नो मितविक्रमः कालनेमिनिहाशौर्यशूरशूरचनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिवा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनित्येश्वरपुरुषर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्रह्मप्रियः. Anything organized, you can stand in front of the temple. Thank you. महायज्ञो विहि स्तवप्रियस्तोत्रं स्तुतस्तोतारणप्रियः पूर्णपूरिता पुण्य पुण्यकीर्तिनामयः वसुप्रदो वासुदेवो वसुवसवनाहरि सत्कति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवास सुयामनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो धृतो दुःखरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्वराननः एको नैकस्सवग्रही यत्तत्परमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली धीरहारिणशून्यो वृदाशीलचलश्चलः अमानीमानसो मान्यो लोकस्वामी त्रिलोकहृत् सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाकजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्पदी चतुरात्मा चतुर्पादश्चतुर्वेदविदेकवान् समावर्तो विवृतात्मा दुर्जयोतरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्मनाभः सुलोचनः अप्पो वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाभूतो महागर्भो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पञ्चन्यः पावनो निलः अमृतांशो मृतवतो सर्वज्ञः सर्वतोमुखः सुलभः सुप्रजः शत्रुतापनः नेत्रोधोतुं करो श्वक्षश्चाणूरान्ध्रणिशूदनः सहस्राक्षी सप्तजिह्वः सप्तैधा सत्त्ववाहनः अमूर्तिनखोचिन्त्यो भयकृद्भयनाशनः अनुर्गुणस्तुषस्तूलो गुणभृण्यर्गुणो महान् अकृतस्वकृतस्वास्य प्रागुंशो वंशवर्धनः वारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रवणः कामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो
नमः अपराधितः सर्वसो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहोरः प्रियकृत्प्रीतिवर्धनः ज्योतिःसुरुचिर्बुधबुद्धिमो बलिर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभद्भोक्ता सुगतो नैकलोकजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलकपिलव्ययः स्वस्तिकः स्वस्तिकः स्वस्ति स्वस्तिभत् स्वस्ति दक्षिणः अरौत्रः कुण्डली चक्रे विक्रम योजितशासनः शब्दादिकः शब्दः शिशिरः शर्वरीकरः अक्रूरः दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः धीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्तश्रीचितमन्योभयापहः चतुरश्लोकवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुरीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजाकरः ऊर्ध्वकः सत्त्वताचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणदः प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्थविस्तारः सविता प्रवितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभृद्यज्ञसाधनः यज्ञान्तकृद्यज्ञयुज्ञम् अन्नमन्नादरेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा गिरीशः पापनाशनः शङ्खखण्डकी चक्रे शार्ङ्गधन्वागदाधः तथाङ्गमाणि रक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुधो नम इति धनमाली गतीशाङ्गी शङ्गी चक्री जनङ्गी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गतीशाङ्गी शङ्गी चक्री जनङ्गी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वरमाली गरीशांगी शंखी चक्री चनंदगी श्रीमान नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु नम इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् यदिदं शृणुयात् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेण समानवः वेदान्तको ब्राह्मणः स्यात् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्यः सदोत्थाय शुचिष्वद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयं प्राप्नोति अमृतमं मखयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्विनिमान् मलरूपगुणान्वितः रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत वेदस्तु मुच्येतापन्न आपदः दुर्गाणि यदि तरत्यासु पुरुषः पुरुषोत्तमम् सुमन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युचरा व्याधि भयं नैवोपजायते इमं स्तवमधीयान श्रद्धा भक्तिसमन्वितः युच्छेतात्मस्तु रक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे व्योमचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विदुतानि महात्मनः ससुरासुरगन्धर्वं स्वयक्षोरजराक्षसम्
वर्चसम् जगद्वशे वर्तवेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं चैतोपलं धृति वासुदेवात्मकान्याभूः क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचारः प्रथमं परिकल्पितः प्रथमो धर्मस्य प्रभुरच्युतः ऋषयः पितरो